शुभसन्ध्या सर्वेभ्यः सर्वाभ्यश्च नमो नमः। श्री ललिता त्रिपुर सुन्दर्याः सहस्रनाम स्तोत्रम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते। नवचम्पकपुष्पाभ नासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणभासुरा। नवविकसित चम्पकपुष्पमिव शोभायमाना नासिका यस्या सा नवचम्पकपुष्पाभ नासादण्डविराजिता ताराकान्ति तिरस्कृत अर्थात ताराकान्त्यापि अधिकतरं शोभायमानं नासाभरणं यस्यां ताराकान्ति तिरस्कारि नासाभरणभासुरां तां देवीं पराम् अम्बिकां ध्यायेत्। कदम्बमञ्जरी क्लप्ता कर्णपूरमनोहरा ताटङ्कयुगलीभूता तपनोडुपमण्डला। मनोहरैः कदम्ब मञ्जरीपुष्पगुच्छैः अलङ्कृता कर्णौ यस्या सा कदम्बमञ्जरीकृप्ता कर्णपूरमनोहरा सूर्यचन्द्रयुगलमण्डले कर्णाभरणौ यस्यां तां ताटङ्कयुगलीभूता तपनोडुपमण्डलां देवीं पराम् अम्बिकां ध्यायेत् इति।